श्री श्रीराधाकृ मुनीन्द्र वृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजैनि कुञ्ज भोविलासिनि व्रजेन्द्र भानु नंदिनी व्रजेन्द्र सोनु संगते कदा करिष्यसि हमाम कृपा कटाक्ष भाजनम् अशोक वृक्ष वल्लरी वितान मंदपस्थिते प्रवाल वाल पल्लव वा प्रभार नांग्री कोमले वराभय सुरात करे प्रभूत कदा करिष्यसिह मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवां सवृभ्रमं सब्रह्मं तिर्गन्तमानपातने निरंतरं वीत प्रतीति नंद नंद कदा करताक्षजनम तदित सुवर्ण चंपक प्रतीप्त गौर विग्रहे मुख प्रभापरास्तकोटी शुमंद शावलोचने कदा करिष्यसि ह मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमन्दिते प्रियानुरागरञ्जिते कलाविलाशपन्दिते अनन्यधन्यकुञ्जराजकाम

तदा करिष्यसि ह मां कृपा कथाक्षभाजनम् मृणालवालवल्लितरङ्गरङ्गदुर्लते लताग्रलास्य लोलनीललोचनावलोकने ललै लुलन्मिलन् मनोग्नमोग्नमोहनाश्रिते कदा करिष्यसिह मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चित्तत्रिरेकम्बुकण्टगे त्रिसूत्रमङ्गली गुणत्रिरत्नदीप्तिधिति

त्नकिङ्किनी कलापमर्य मञ्जुले करीन्द्रुन्द दन्दिकावरोह सोभगोरुके कदा करिष्यसिंह मां कृपा कटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिघ्वनातिगौरवे विलोलहेमवल्लरिविदं विचारु चक्रमे कदा करिष्यसि मां कृपा कदाक्षभाजनम् hmm. अनतकोटिव विष्णुकनम्रपदर्चित हिमाद्रिजुम जी चावर प्रदे अपार सिद्धिदीदांगुीन के कदा क्यकनम मखेश्वरि क्रियेश्वरि स्वदेश्वरि सुरेश्वरि त्रिवेदभारतीश्वरि प्रमाणशासनेश्वरि रमेश्वरि क्षमेश्वरि प्रमोदकाननेश्वरि व्रजेश्वरी व्रजाधिपेश्चिराधिके नमोऽस्तु नमोस्तुते इति मामद्भुतं स्तवं निशं यभानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनं भवेत् तदैव सञ्चित त्रिरूपकर्मनाशनं भवेत् तदा व्रजेन्द्रशुनो मण्डलप्रविशनम् राकायं च सिता ं यां दास्यं यां च विशुधति एकादश्यां त्रैदश्यां यपते साधक सुति यं यं कामयते कामं तं तं आप्नोत् निधका राधा कृपा कर्ताक्षिणा भक्ती स्यात्प्रेमलक्षणा

तेन सदक्षणादिव तुष्टादते महावरं ये न पश्यति नेत्राभ्यां तत्प्रियं श्याम सुन्दरं नित्यलीलाप्रवेशं च ददाति श्रीव्रजाधिप अत परतरं प्रत्यं वैष्णवस्य न विद्यते की श्रीमद् नाये शिरादिकाय कृपा कथा श्रुत्रम संपूर्णम शिराधा कृष्ण भगवान की जय छपपा की जय गुरु महाराज की जय ब्यूटीफुल थैंक यू सो मच करुणा करुणामंदा ब्यूटीफुल